श्रीमद् रामायणे सुन्दरकाण्डे षट्पञ्चाशः सर्गः। ततस्तां शिंशपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षता। ततस्तं प्रस्थितं सीता वीक्षमाना पुनः पुनः भद्रस्नेहान्वितं वाक्यं हनूमन्तम् अभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः। शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेदधि काकुत्स्थः तत्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवेदाघवशूरस्य तथा त्वम् उपपादय। तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्य हनुमांस्तस्य वाक्यम् उत्तरमब्रवीत्। क्षिप्रमेषति काकुत्स्थो हैरिक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति। एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत्। ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठम् अरिष्टम् अरिमर्दनः। तुङ्गपद्मगचष्टाभिः नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्भोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैः लोचनैरिव धातुभिः तोयौगनिष्पनैर्मन्द्रैः प्राधीतमिव सर्वतः प्रगीतमिव विस्पष्टैः नानाप्रस्रवणस्वनैः देवदारुभिरत्युच्चैः ऊर्ध्वबाहुम् इव स्थितं प्रपादजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्बमाने शरद्घनैः वेणुभिर्मारुदोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षात् घोरैराशिविषोत्तमैः निहारकृतगम्भीरैः ध्यायन्तमिव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तमिव सर्वतः जृम्भमानमिवाकाशे शिखरैरभ्रशालिभिः कूटैश्च बहुधा कीर्णैः शोभितं बहुकन्दरैः सालतालाश्वकर्णैश्च वंशैश्च बहुभिर्वृतं लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतं नानामृगगणाकीर्णं धातुनिष्यन्दभूषितं बहुप्रस्रवणोपेतं शिलासञ्चयसङ्कटं महर्षि यक्षगन्धर्व किन्नरोरगसेवितं लतापादपसम्बाधं सिंहातुषितकन्दरं व्याघ्रसङ्गसमाकीर्णं स्वादुमूलफलोदकं तमारुरोह हनुमान् पर्वतं प्लवगोत्तमः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्ता रम्येषु गिरिशानुषु
सघोषा समशीर्यन्त शिलाचूर्णीकृतास्ततः सतमारुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवनाम्बसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिषेवितं समारुत इवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरां दिशं स तदा पीडितस्तेन कपिना पर्वतोत्तमः रराससहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पदद्भिरपि च द्रुमैः तस्योरुवेगोन्मदिताः पादपा पुष्पशालिनः निपेदुर्पूतले रुग्णाः शक्रायुधहता इव गन्धरोदरसंस्थानां पीडितानां महोजसा सिंहानां निनदो भीमो नभो बिन्दन् हि शुश्रुवे स्रस्तव्याविद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणो बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरोरगगन्धर्व यक्षविद्याधरास्तदा पीडितं तं नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः स वृक्षशिखरोदग्रः प्रविवेश रसातलं दशयोजनविस्तारः 30 योजनमुच्छ्रितः धरण्यां समतां यातः स बभूव धराधरः सलिलङ्गैषुर्भीमं सलीलं लवणार्णवं कल्लोलास्पालवेलान्तम् उत्पपात नभो हरिः इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे 56 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।